न माधवसमो देवो न च मध्वसमो गुरुः न तद्वाक्यसमं शास्त्रम् न च तस्य समः पुमान् भीमसेन समो नास्ति सेनयोरुभयोरपि पाण्डित्ये च पटुत्वे च शूरत्वे च बलेऽपि च बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। गुरु महाराज गुरु जय जय पूर्ण प्रज्ञ सद्गुरु। गुरु महाराज गुरु जय जय पूर्ण प्रज्ञ सद्गुरु। गुरु महाराज